येषां न माता न पिता न बन्धुः न अन्यगोत्रीणः ते सर्वे तृप्तिमायान्तु मयोत्सृष्टैः कुशोदकैः तृप्त्यत तृप्त्यत तृप्त्यत। येषां न माता न पिता न बन्धुः न अन्यगोत्रीणः ते सर्वे तृप्तिमायान्तु मयोत्सृष्टैः कुशोदकैः तृप्त्यत तृप्त्यत तृप्त्यत। येषां न माता न पिता न बन्धुः न अन्यगोत्रीणः ते सर्वे तृप्तिमायान्तु मयोत्सृष्टैः कुशोदकैः तृप्त्यत तृप्त्यत तृप्त्यत।